तुलस्या रक्षितं सर्वं जगते तच्चराचरं या विनिर्हन्ति पापानि दृष्टा वा पापिभिर्नरैः नमस्तुलस्यतितरां यस्यै दत्ता बलिः कलौ कलयन्ति सुखं सर्वं स्त्रियो वश्यास्तथा परे तुलस्या नापरं किञ्चित् दैवतं जगदीतले यया पवित्रितो लोको विष्णुशङ्केन वैष्णवैः तुलस्याः पल्लवं विष्णोः शिरस्यारोपितं कलौ आरोपयति सर्वाणि श्रेयांसि वरमस्तके तुलस्यां सकला देवा वसन्ति सततं यता अतस्तयार्चयेत् लोके सर्वान् देवान् समर्चयन् नमस्तुलसि सर्वज्ञे पुरुषोत्तमवल्लभे पाहि मां सर्वपापेभ्यः